वायुपुराणम् उत्तरार्धम् षट्त्रिंशोऽध्यायः विष्णुमाहात्म्य कीर्तनम् सुत उवाच एवमाराध्य देवेशम् ईशानम् नीललोहितम् ब्रह्मेति प्रणतस्तस्मै प्राञ्जलिर्वाक्यमब्रवीत् काव्यस्य गात्रम् संस्पृश्य हस्तेन प्रीतिमान् भवः निकामम् दर्शनम् दत्त्वा तत्रैवान्तरधीयत ततः सोऽन्तर्हिते तस्मिन् देवेशानुच्चरे तदा तिष्ठन्तीम् प्राञ्जलिर्भूत्वा जयन्तीमिदमब्रवीत् कस्य त्वम् सुभगे का वा दुःखिते मयि दुःखिता महत तपसा युक्तम् किमर्थम् माञ्जुगोपसि अनया सततम् भक्त्या प्रश्रयेण दमेन च स्नेहेन चैव सुश्रोणे प्रीतोऽस्मि वरवर्णिनि किमिच्छसि वरारे कस्ते कामः समृद्ध्यताम् तं ते सम्बोरयाम्यद्य यद्यपि स्यात् सुदुर्लभम् एवमुक्ता ब्रवीदनं तपसा ज्ञातुमर्हसि चिकीर्षितं मे ब्रह्मिष्ठस्त्वं हि वेत्त यथा तथम् एवमुक्ते ब्रवीदेनां दृष्ट्वा दिव्येन चक्षुषा माहेन्द्रे त्वं वरारोहे मद्भितार्थमिहागता मया सह त्वं सुश्रोणे दशवर्षाणि भामिनी अदृश्यं सर्वभूतैस्तु संप्रयोगमिच्छसि देवेन्द्रानलवर्णाभे वरारोहे सुलोचने इमं वृणीष्व कामं ते मत्तो वै वल्गो भाषिणी एवं भवतु गच्छामो गृहान् वै मत्तकाशिनी ततः स्वगृहमागम्य जयन्त्या सहित प्रभुः सत्तया संवसद्देव्या दशवर्षाणि भागशः अदृश्य सर्वभूतानां मायया संवृतस्तदा कृतार्थमागतं दृष्ट्वा काव्यं सर्वे धिते सुताः अभिजग्मुर्गृहं तस्य मुदितास्ते दिदृक्षवः गता यदा न पश्यन्तो जयन्त्या संवृतं गुरुं दाक्षिण्यं तस्य तद्बुद्ध्वा प्रतिजग्मुर्यथा गतम् बृहस्पतिस्तु समृद्धं ज्ञात्वा काव्यं चकारः पित्रर्थे दशवर्षाणि जयन्त्या हितकाम्यया बुद्ध्वा तदन्तरं सोत दैत्यानामिव चोदितः काव्यस्य रूपमास्थाय सोऽसुरान् समभाषत ततः समागतान् दृष्ट्वा बृहस्पतिरुवाच तान् स्वागतं मम याज्ञानां सम्प्राप्तोऽस्मि हिताय च अहं बोध्यापयिष्यामि प्राप्ता विद्या मया हि सा
ततस्ते हृष्टमनसो विद्यार्थमुपपेदिरे पूर्णकामस्तदा तस्मिन् समये दशवार्षिके ययौ च समकालं स सद्योत्पन्नमतिस्तदा समयान्ते देवयाणि सद्यो जाता सुता तदा बुद्धिं चक्रे ततश्चापि याज्ञानां प्रत्यवेक्षणे बुद्धिं चक्रे ततश्चापि याज्ञानां प्रत्यवेक्षणे शुक्रवच देवि गच्छामहे द्रष्टुं तव याज्ञान् शुचिस्मिते विभ्रांत प्रेक्षिते साध्वी त्रिवर्णायत लोचने एवमुक्ता ब्रवीत् देवी भज भक्तान् महाव्रत येष ब्रह्मन् सतां धर्मो न धर्मं लोपयामि ते सोत उवाच ततो गत्वा सुरान् दृष्ट्वा देवाचार्येण धीमता वाञ्छितान् काव्यरूपेण वेदसासुरमब्रवीत् काव्यं मां तात जानीध्वं येष ह्याङ्गिरसो भुवि वञ्चिता बत योऽयं वै मयि शक्ते तु दानवाः श्रुत्वा तथा ब्रुवाणन्तं सम्भ्रान्तादितेजस्ततः प्रेक्षन्ते स्म ह्युभौ तत्र सितासित शुचिस्मितौ सम्प्रमूढा स्थिता सर्वे प्रापद्यन्त न किञ्चन ततस्तेषु प्रमूढेषु काव्यस्तान् पुनरब्रवीत् आचार्यो योऽहं काव्यो देवाचार्योऽयमङ्गिराः अनुगच्छत मां सर्वे त्यजतैनं बृहस्पतिम् एवमुक्ता सुरा सर्वे तावृभौ समवैक्षत तदा सुरा विशेषन्तो न व्यजानंस्तयोर्द्वयोः बृहस्पतिरुवाचैतान्न सम्भ्रान्तोऽयमङ्गिराः काव्योऽहं यो गुरुर्दैत्या मद्रूपोऽयं बृहस्पतिः सम्मोहयति रूपेण मामकेनैष ओसुराः श्रुत्वा तस्य ततस्ते वै सम्मन्त्र्यार्थवचो ब्रुवन् अयन्नो दशवर्षाणि सततं शास्ति वै प्रभुः येष वै गुरोरस्माकम् अन्तरे सुरयं द्विजः ततस्ते धानव सर्वे प्रणिपत्याभिवद्य च वचनं जगृहुस्तस्य चिराभ्यासेन मोहिताः उच्चुस्तमसुरा सर्वे क्रुद्धा संरक्तलोचनाः अयं गुरोरहितेऽस्माकं गच्छ त्वं नासिनो गुरुः भार्गवोऽङ्गिरसो वायं भवत्वे वैशनो गुरुः स्थिता वयं निदेशेऽस्य गच्छ त्वं साधु माचिरम् एवमुक्त्वा सुरा सर्वे प्रापद्यन्त बृहस्पतिम् यदा न प्रतिपद्यन्ते तेनोक्तं तन्महद्धितम् चुकोप भार्गवस्तेषाम् अवलेपेन वै तदा
बोधिता हे मया यस्मान् न मां भजत दानवाः तस्मात् प्रनष्ट संज्ञां वै पराभवङ्गमिष्यथ ये देव्याहृत्य तान् काव्य जगामात यथा गतम् ज्ञात्वा भीषस्तानसुरान् काव्येन तु बृहस्पतिः कृतार्थ स तदा हृष्टः स्वं रूपं प्रत्यपद्यत बुद्ध्वा सुरांस्तदा भ्रष्टान् कृतार्थोऽन्तरधीयत ततः प्रणष्टे तस्मिंस्ते विभ्रान्ता दानवास्तदा अहो दिग्वञ्चितास्मेह परस्परमथा ब्रुवन् पृष्टतो विमुखाश्चैव ताडिता भेदसा वयम् दग्धाश्चैवोपयोगाच्च स्वे स्वेच्छार्थेषु मायया ततोऽसुरा परित्रस्ता देवेभ्यस्त्वरितायुः प्रह्लादमग्रत कृत्वा काव्यस्यानुगमं पुनः ततः काव्यं समासाद्य अभितस्तु रवाङ्मुखाः तानागतान् पुनर्दृष्ट्वा काव्यो याज्ञानुवाचः मयापि बोधिता काले यतो मां नाभिनन्दथ ततस्तेनावलेपेन गतायुक्तं पराभवम् प्रह्लादस्तमथोवाच मानं त्वं त्यज भार्गव स्वान्याज्ञान् भजमानांश भक्तांश्चैव विशेषतः त्वया पृष्टा वयं तेन देवाचार्येण मोहिताः भक्तानर्हसि नस्त्रातुं ज्ञात्वा दीर्घेन चक्षुषा यदि नस्त्वं न कुरुषे प्रसादं भृगुनन्दन अपद्यातास्त्वया ह्यद्य प्रवेक्ष्यामो रसातलम् सोतवच ज्ञात्वा काव्यो यथा तत्त्वं कारुण्येनानुकम्पया एवमुक्तोऽनुनीतस्स स्तुतकोपं न्ययच्छत उवाचेदन्नभेतव्यं न गन्तव्यं रसातलम् अवश्यं भावे ह्यर्थोऽयं प्राप्तो वो मये जाग्रते न शक्यमन्यथा कर्तुं दृष्टं हे बलवत्तरम् संज्ञा प्रणष्टाया ओद्य कामं तां प्रति लप्स्यथ प्राप्तपर्याय कालो वा इति ब्रह्माभ्यभाषत मत्प्रसादाच्च युष्माभिर्भुक्तं त्रैलोक्यमूर्जितम् युगाख्यो दश सम्पूर्णो देवानाक्रम्य मूर्धनि तावन्तमेव कालं वै ब्रह्मा राज्यमभाषत सावर्णिके पुनस्तुभ्यं राज्यं किल भविष्यति लोकानामीश्वरो भावे पौत्रस्तव पुनर्बलिः एवं किल महं प्रोक्तः पौत्रस्ते ब्रह्मणा स्वयं तथाहृतेषु लोकेषु तपोस्य न किल भवत्
यस्मात् प्रवृत्त यश्चास्य न कामानभि संधिताः तस्मादजेन प्रीतेन दत्तं सावर्णिकेतरे देवराज्यं बलिर्भाव्यं यते मामीश्वरो ब्रवीत् तस्मादद्रश्यो भूतानां कालाकांक्षे सतिष्ठति प्रीतेन चामरत्वं वै दत्तं तुभ्यं स्वयं भुवा तस्मान्निरुत्सुकत्वं वै प्रियायं सह माकुलः न च शक्यं मया तुभ्यं परस्ताद्वै विसर्पितुम् ब्रह्मणा प्रतिषिद्धोऽस्मि भविष्यं जानता प्रभो इमौ च शिष्यौ द्वौ मह्यं तुल्यावेतौ बृहस्पते दैवतैः सह संरब्धान् सर्वान् वो धारयिष्यतः एवमुक्तस्तो दैतेयाः काव्येनाक्लिष्टकर्मणा ततस्ताभ्यां ययुः सार्धं प्रह्लादप्रमुखस्तदा अवश्यं भावमर्तत्वं श्रुत्वा शुक्राच्च दानवाः सकृदशंसमानास्ते जयं काव्येन भाषितम् दंशिता स्वयुधा सर्वे ततो देवान् समाह्वयन् अत देवासुरान् दृष्ट्वा संग्रामे समुपस्थितान् ततः संवृत्त सन्नाहा देवास्तान् समयोधयन् दैवासुरे ततस्तस्मिन् वर्तमाने शतं समाः अजयन्नः सुरा देवान् भग्ना देव अमन्त्रयन् देव ऊचुः षण्डामार्कप्रभावं न जानीमस्तव सुरैर्वयम् षण्डामार्कप्रभावं न जानीमस्त्व सुरैर्वयं तस्माद्यज्ञं समुद्दिश्य कार्यं चात्महि तञ्चयत् तज्ज्ञानापहृतावेतो कृत्वा जेष्यामहे सुरान् अतो पामन्त्रयन् देवाः षण्डामार्कौ तु तावुभौ यज्ञे समाह्वयिष्यामस्त्यजतमसुरान्विजौ ग्रहं तं वा ग्रहीष्यामो ह्यनुजित्यतो दानवान् एवं तत् यजतुस्तौ तु षण्डामार्कौ तदासुरान् ततो देव जयं प्राप्ता धानवश्च पराभवम् देवासुरान् पराभाव्य षण्डामार्कावुपागमन् काव्यशापाभिभूताश्च ह्यनाधाराश्च ते पुनः वद्यमानास्तदा देवैर्विविशुस्ते रसतलम् एवं विरुध्यमास्ते वै कृताशक्रेण दानवाः ततः प्रभृते शापेन भृगो नैमित्तिकेन च यज्ञे पुनः पुनर्विष्णोर्यज्ञे च शिथिले प्रभुः कर्तुं धर्मव्यवस्थानम् अधर्मस्य च नाशनम् प्रह्लादस्य निदेशे तु ये सुरान् व्यवस्थिताः मनुष्यवद्यांस्तान् सर्वान् ब्रह्मा व्याहारयत् प्रभुः
धर्मान्नारायणस्तस्मान् शम्भूतश्चाक्षुषेन्तरे यज्ञं प्रवर्तयामास चैत्ये वैवस्वतेन्तरे प्रादुर्भावे तदान्यस्य ब्रह्मैवासीत् पुरोहितः चतुर्थ्यां तु युगाख्यायाम् आपन्नेष्वः सुरेष्वथ सम्भूतस समुद्रान्तर्हिरण्यकशे पूर्वधे द्वितीयो नरसिंहो भूद्रुद्धसुरपुरःसरः द्वितीयो नरसिंहो भूद्रुद्धसुरपुरःसरः बलि संस्थेषु लोकेषु त्रेतायां सप्तमे युगे दैत्येस्त्रैलोक्ये आक्रान्ते तृतीयो वामनो भवत् संक्षिप्यात्मानमङ्गेषु बृहस्पते पुरःसरम् यजमानन्तो दैत्येन्द्रमदित्याकुलनन्दनः द्विजो भूत्वा शुभे काले बलिं वैरोचनं पुरा त्रैलोक्यस्य भवान् राजा त्वयि सर्वं प्रतिष्ठितम् दातुमर्हसि मे राजन् विक्रमांस्त्रीनिति प्रभुः ददामीत्येव तं राजा बलिर्वैरोचनो ब्रवीत् वामनन्तं च विज्ञाय ततो नो मुदेत स्वयं सवामनो दिवं कं च पृथिवीं च द्विजोत्तमाः त्रिविक्रमैर्विश्वमिदं जगदाक्रामत प्रभुः अत्यरेक्ष्यत भूतात्मा भास्करं स्वेन तेजसा प्रकाशयन् दिशः सर्वाः प्रदेशश्च महायशाः शुशोभे स महाबाहुः सर्वलोकान् प्रकाशयन् आसुरीं श्रियमाहृत्य त्रीन् लोकांश्च जनार्दनः सपुत्रपौत्रान् सुरान् पातालतलमानयत् नमुच्चे शम्बरश्चैव प्रह्लादश्चैव विष्णुना क्रूराहता विनिर्धूता दिश सम्प्रतिपेदिरे महाभूतानि भूतात्मा सविशेषाणि माधवः कालञ्च सकलं विप्रांस्तत्राद्भुतमदर्शयत् तस्य गात्रे जगत्सर्वम् आत्मानमनो पश्यति न किञ्चिदस्ति लोकेषु यदव्याप्तं महात्मना तद्वैरूपमुपेन्द्रस्य देवदानवमानवाः दृष्ट्वा सम्मुहुः सर्वे विष्णुतेजो विमोहिताः बलिशिलो महापाशैः सबन्धो ससुहृद्गणः विरोचनकुलं सर्वं पाताले सन्निवेशितम् ततः सर्वामरैश्वर्यं दत्त्वेन्द्राय महात्मने मानुषेषु महाबाहुः प्रादुरासिज्जनार्दनः एतास्तिस्र स्मृतास्तस्य दिव्या सम्भूतयशुभाः मानुष्या सप्तयास्तस्य शापजांस्तान्निबोधत
त्रेतायुगे तु दशमे दत्तात्रेयो बभूवः नष्टे धर्मे चतुर्थश्च मार्कण्डेय पुरःसरः पञ्चम पञ्चदश्यां तु त्रेतायां सम्बभूवः मान्धातुश्चक्रवर्तित्वे तस्थोत्तत्यपुरःसरः एकोनविंशे त्रेतायां सर्वक्षत्रान्तको भवत् जामदग्न्यस्तता षष्ठो विश्वामित्रपुरःसरः चतुर्विंशे युगे रामो वसिष्ठेन पुरोधसा सप्तमो रावशस्यार्थे यज्ञे दशरथात्मजः सप्तमो रावणस्यार्थे यज्ञे दशरथात्मजः अष्टमो द्वापरे विष्णोरष्टाविंशे पराशरात् वेदव्यासस्ततो यज्ञे जातु कर्णपुरःसरः तथैव नवमो विष्णोरदित्या कश्यपात्मजः देवक्यां वसुदेवात्तो भृण्णगार्ग्यपुरःसरः अप्रमेयो नियोज्यश्च यत्र कामचरो वशी क्रीजते भगवान् लोके बालक्रीजनकैरिव न प्रमातुं महाबाहुः शक्योऽसौ मधुसूदनः परं परममेतस्मात् विश्वरूपान्न विद्यते अष्टाविंशतिमेतद्वापरस्यांश संक्षये नष्टे धर्मे तदा यज्ञे विष्णुर्वृष्णिकुले प्रभुः कर्तुं धर्मव्यवस्थानम् असुराणां प्रणाशनम् मोहयन् सर्वभूतानि योगात्मा योगमायया प्रविष्टो मानुषीं योनिं प्रच्छन्नश्चरते महीं विहारार्थं मनुष्येषु सान्दीपने पुरःसरम् यत्र कंसञ्च शाल्वञ्च द्विविधञ्च महासुरम् अरिष्टं वृषभञ्चैव पूतनां केशिनम् अयम् नागं कुवलयापीडं मल्लराजगृहाधिपं दैत्यान् मानुषदेहस्थान् सोदयामास वीर्यवान् चिन्नं बाहुसहस्रञ्च बाणस्याद्भुतकर्मणः नरकश्च हतसंख्ये यवनश्च महाबलः हृतानि च महीपानां सर्वरत्नानि तेजसा दुराचाराश्च निहताः पार्थिवाये रसातले एते लोकहितार्थाय प्रादुर्भावा महात्मनः अस्मिन्नेव युगे क्षीणे सन्ध्याश्लिष्टे भविष्यति कल्किर्विष्णो यशा नाम पाराशर्य प्रतापवान् दशमो भाव्यसम्भूत याज्ञवल्क्यपुरःसरः अनुकर्षन् सर्वसेनां हस्त्यश्वरथसङ्कुलाम् प्रगृहीता युधौर्विप्रैर्वृतशतसहस्रशः नात्यर्थं धार्मिका ये च धर्मद्विषक्वचित्
ईदीच्यान् मध्यदेशांश्च तथा विन्ध्यापरान्तिकान् तथैव दाक्षिणात्यांश द्रवीजान् सिंहलैः सह गान्धारान् पारदांश्चैव पह्लवान्यवनाञ्चकान् तुषारान् बर्बरांश्चैव पुलिन्दान्धरधन्खसान् लम्पाकान् अन्धकान् रुद्रान् किरातांश्चैव सप्रभुः प्रवृत्तचक्रो बलवान् म्लेच्छानामन्तकृद्बलीम् अदृश्य सर्वभूतानां पृथिवीं विचरिष्यति मानव सतो संजज्ञे देवस्यांशेन धीमतः पूर्वजन्मने विष्णुर्यः प्रमितिर्नाम वीर्यवान् गात्रेण वै चन्द्रसमः पूर्णे कलियुगे भवत् इत्येतास्तस्य देवस्य दश सम्भूतयः स्मृताः तं तं कालञ्च कार्यञ्च तत्तदुद्दिश्य कारणम् अंशेन त्रिषु लोकेषु तास्तायोनि प्रपत्स्यते पञ्चविंशोत्तिते कल्पे पञ्चविंशति वै समाः विनिघ्नन् सर्वभूतानि मानुषानेव सर्वशः कृत्वा बीजावशेषान्तो महीं क्रूरेण कर्मणा संशातयित्वा वृषलान् प्रायशस्तान् धार्मिकान् ततः स वै तदा कल्केश्चरितार्थ ससैनिकः कर्मणा निहता ये तो सिद्धास्ते तु पुनः स्वयम् अकस्मात् कुपितान्योन्यं भविष्यन्ति च मोहिताः क्षपयित्वा तु तान् सर्वान् भाविनार्थेन चोदितान् गङ्गा यमुनयोर्मध्ये निष्ठां प्राप्स्यति सानुगः ततो व्यतीते कल्कौ तु सामान्यैः सह सैनिकैः नृपेष्वत विनष्टेषु तदा त्वप्रग्रह प्रजाः रक्षणे विनिवृत्ते तु हत्वा चान्योन्यमाहवे परस्पराहृताश्वासा निराक्रन्धा सुदुःखिताः पुराणी हित्वा ग्रामांश्च तुल्यास्ता निष्परिग्रहाः प्रणष्टश्रुतिधर्माश्च नष्टधर्माश्रमास्तथा ह्रस्वा अल्पायुषश्चैव वनौकस इमे स्मृताः सरित्पर्वतसेविन्यः पत्रमूलफलाशनाः चिरपत्राजिनधराः शङ्करं घोरमास्थिताः अल्पायुषो नष्टवार्ता बह्वा बाधा सुदुःखिताः एवं कष्टमनुप्राप्ताः कलिसन्ध्यं शके तदा प्रजाक्षयं प्रयास्यन्ते सार्धं कलियुगेन तु क्षीणे कलियुगे तस्मिन् प्रवृत्ते च कृते पुनः प्रपत्स्यन्ते यतान्यायं स्वभावादेव नान्यथा एतेतत् कीर्तितं सर्वं देवासुरविचेष्टितं यदो वंश प्रसङ्गेन महत्वो वैष्णवं यशः
चतुर्वसोस्तु प्रवक्ष्यामि पूरोर्द्रुह्योरनुस्तथा। इति श्रीमहापुराणे वायुप्रोक्ते विष्णुमाहात्म्यकथनं नाम षट्त्रिंशोऽध्यायः।